जलेन शीतलीकरणं देवताभिवन्दनम् आत्माभिवन्दनं पुष्पैः अर्चितं देवैः समर्पितम् आयार्तिग्रहणम्। श्रीपुराणपुरुषोत्तमाय नमः। मन्त्रपुष्पाञ्जलि। हरिः ओं जनेन जगमयन्तदेवा अस्ताडधर्माडभुखण्डा सन्नतेहनाकम् महिमानहं सुसंकृतपूर्वे शाध्याः सन्ति देवाः। हरिः ओं एकदन्ताय विद्महे वक्रदण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। हरिः ओं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरिः ओं महालक्ष्मी च विद्महे विष्णुपत्नीश्च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओं कात्यायनीश्च विद्महे कन्याकुमारीश्च धीमहि तन्नो दुर्गे प्रचोदयात्। श्रीवन्ति कामकुलचम्पकपाटलाब्जैर् पुण्यागजातकरवीरलसालपु